श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 87तमः सर्गः। एवमुक्त्वा तु सौमित्रिं जातहर्षो विभीषणः धनुष्पाणिनमादाय त्वरमाणो जगामः। अविदूरं ततो गत्वा प्रविश्य च महद्वनं दर्शयामास तत्कर्म लक्ष्मणाय विभीषणः। नीलजीमूतसङ्काशं न्यग्रोधं भीमदर्शनं तेजस्वी रावणभ्राता लक्ष्मणाय न्यवेदयत्। इहोपहारं भूतानां बलवान् रावणात्मजः उपहृत्य ततः पश्चात् संग्रामम् अभिवर्तते। अदृश्यः सर्वभूतानां ततो भवति राक्षसः निहन्ति समरे शत्रून् बध्नाति च शरोत्तमैः। तमप्रविष्टं न्यग्रोधं बलिनं रावणात्मजं विध्वंसयशरैः तीक्ष्णैः सरथं साश्वसारथिम्। तथेत्युक्त्वा महातेजाः सौमित्रिः मित्रनन्दनः बभूवावस्थितस्तत्र चित्रं विस्फारयन् धनुः। सरथेनाग्निवर्णेन बलवान् रावणात्मजः इन्द्रजित् कवचीधन्वी सध्वजः प्रत्यदृश्यत। तमुवाच महातेजाः पौलस्त्यम् अपराजितम् समाह्वये त्वां समरे सम्यग्युद्धं प्रयच्छ मे। एवमुक्तो महातेजाः मनस्वी रावणात्मजः अब्रवीत् परुषं वाक्यं तत्र दृष्ट्वा विभीषणम्। इह त्वं जातसंवृद्धः साक्षाद्भ्राता पितुर्मम कथं द्रुह्यसि पुत्रस्य पितृव्यो मम राक्षसा। न ज्ञाति त्वं न सौहार्दं न जातिस्तव दुर्मते प्रमाणं न च सौन्दर्यं न धर्मो धर्मदूषणा। शोच्यस्त्वमसि दुर्बुद्धे निन्दनीयश्च साधुभिः यस्त्वं स्वजनमुत्सृज्य परभृत्यत्वमागतः। नैतत्शिथिलया बुद्ध्या त्वं वेत्सि महदन्तरं क्व च स्वजनसंवासः क्व च नीचपराश्रयः। गुणवान् वा परजनः स्वजनो निर्गुणोऽपि वा निर्गुणः स्वजनः श्रेयान् यः परः पर एव सः। यः स्वपक्षं परित्यज्य परपक्षं निषेवते स स्वपक्षे क्षयं प्राप्ते पश्चात् तैरेव हन्यते। निरनुक्रोशता चेयं यादृशी ते निशाचरा स्वजनेन त्वया शक्यं परुषं रावणानुजा। इत्युक्तो भ्रातृपुत्रेण प्रत्युवाच विभीषणः अजानन्निव मच्छीलं किं राक्षसा विकथसे। राक्षसेन्द्रसुता साधो पारुष्यं त्यज गौरवात् कुले यद्यप्यहं जातः रक्षसां क्रूरकर्मणां गुणोऽयं प्रथमो नॄणां
तन्मे शीलम् अराक्षसम् न रमे दारुणेनाहम् न चाधर्मेण वै रमे भ्रात्रा विषमशीलेन कथं भ्राता निरस्यते धर्मात् प्रच्युतशीलं हि पुरुषं पापनिश्चयं त्यक्त्वा सुखमवाप्नोति हस्तादासी विषं यथा हिंसा परस्वहरणे परदाराभिमर्शनं त्याज्यमाहुर्दुराचारं वेश्म प्रज्वलितं यथा परस्वानाञ्च हरणं परदाराभिमर्शनं सुहृदाम् अतिशङ्का च त्रयो दोषाः क्षयावहाः महर्षीणां वधो घोरः सर्वदेवैश्च विग्रहः अभिमानश्च कोपश्च वैरित्वं प्रतिकूलता ये ते दोषा मम भ्रातुः जीवितैश्वर्यनाशनाः गुणान् प्रच्छादयामासुः पर्वतानिवतो यदाः दोषैरेतैः परित्यक्तः मया भ्राता पिता तव नेयमस्ति पुरी लङ्का न च त्वं न च ते पिता अतिमानी च बालश्च दुर्विनीतश्च राक्षसा बद्धस्त्वं कालपासेन ब्रूहि मां यद्यदिच्छसि अद्य ते व्यसनं प्राप्तं किं मां त्वमिह वक्ष्यसि प्रवेष्टुं न त्वया शक्यः न्यग्रोधो राक्षसाधमा धर्षयित्वा च काकुत्स्थौ न शक्यं जीवितुं त्वया युध्यस्व नरदेवेन लक्ष्मणेन रणे सह हतस्त्वं देवता कार्यं करिष्यसि यमक्षये निदर्शयस्वात्मबलं समुद्यतं कुरुष्व सर्वायुधसायकव्ययं न लक्ष्मणस्यैत्यहि बाणगोचरं त्वमद्य जीवन् सबलो गमिष्यसि इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 87तमः सर्गः।